श्रीचन्द्रस्तोत्रः। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः।
ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः ॐ श्वेताम्बरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः ॐ श्वेताम्बरः श्वेतवपुः किरीटी
श्वेतधुतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः सशाकः श्रेयांशी महं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्यो सधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः